श्री दत्तात्रेय ध्यान मंत्र व स्तुती। या श्लोकांचं नित्य पठण केल्यास मनोदौर्बल्य जाऊन मन खंबीर होतं, भय नाहीसं होऊन मनुष्य निर्भय होतो, मनाचा चंचलपणा जातो, आध्यात्मिक मार्गात प्रगती होते, आधी भौतिक, आध्यात्मिक व आधी दैविक ताप नष्ट होतात, मनाची एकाग्रता वाढते आणि दत्तात्रयाच्या कृपेने सर्व मार्ग सुखकर होतात। ही या स्तोत्राची फलश्रुती आहे। श्री गणेशाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले डमरुत्रिशूले, यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तमत्रिवरदम् भुजषट्कयुक्तम्, मन्दारमूले मणिमण्डपस्थितम् सुवर्णदानैकनिबद्धदीक्षम्, ध्यायेत्परीतम् नवनाथसिद्धैः दारिद्र्यदावानलकालमेघैः, दिगम्बरम् भस्म सुगन्धलेपनम् जटाजूटम् दण्डकमण्डलुधरम्, पद्मासनस्थम् च शशिसूर्यनेत्रम् दत्तात्रेयम् ध्यानमभीष्टसिद्धिदम्। दत्तात्रेयम् शिवम् शान्तम् इन्द्रनीलनिभम् प्रभुम्, आत्ममायारतम् देवम् अवधूतम् दिगम्बरम्, भस्मोद्धूलितसर्वाङ्गम् जटाजूटधरम् विभुम्, चतुर्बाहुमुदाराङ्गम् प्रबुद्धकमलेक्षणम्, जटाधरम् पाण्डुरङ्गम् शूलहस्तम् कृपानिधिम्, सर्वरोगहरम् देवम् दत्तात्रेयमहम् भजे। आदौ ब्रह्मा मध्ये विष्णुः अन्ते देवः सदाशिवः, मूर्तित्रयस्वरूपाय दत्तात्रेय नमोऽस्तु ते। शूलहस्तगदापाणे वनमाला सुकन्धरम् यज्ञसूत्रधरम् ब्रह्मन् दत्तात्रेय नमोऽस्तु ते। ब्रह्मानन्दम् परमसुखदम् केवलम् ज्ञानमूर्तिम्, द्वन्द्वातीतम् गगनसदृशम् तत्त्वमस्यादिलक्ष्यम्, एकम् नित्यम् विमलमचलम् सर्वधी साक्षिभूतम्, भावातीतम् त्रिगुणरहितम् सद्गुरुम् नमामि। काषायवस्त्रम् करदण्डधारिणम् कमण्डलुम् पद्मकरेण शङ्खम्, चक्रम् गदाभूषितभूषणाढ्यम् श्रीपादराजम् शरणम् प्रपद्ये। दत्तात्रेयो महायोगी भगवान् भूतभावनः, चतुर्भुजो महाविष्णुः योगसाम्राज्यदीक्षितः। दत्तात्रेयी ब्रह्मविद्या संवेद्यानन्दविग्रहम्, त्रिपान्नारायणाकारम् दत्तात्रेयमुपास्महे। जगदङ्कुरकन्दाय सच्चिदानन्दमूर्तये, दत्तात्रेयाय योगीन्द्र चन्द्राय परमात्मने।